नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये शबरिगिर्याम् आगन्तुकानां तीर्थाटकानां कृते सुरक्षिताः रथ्याः निर्मातुं 50,400 कोटिरूप्यकाणि व्ययीकरिष्यन्ति इति केरळ सार्वजनीन निर्मिति मन्त्री श्री PK बशीर् महोदयः प्रास्तौत्। रथ्यानवीकरणं सुरक्षितक्रमाः आगामिनि वर्षेषु स्थगितानि निर्माणप्रवर्तनानि च पुनरारब्धुं धर्मसमाहरणद्वारा शक्यतेति सः प्रतीक्षां करोति स्म। सार्वजनीन संघाः रथ्याधिकारिणः केरळ जलसंघ अधिकारिणश्च संयुक्तं योगमाहूय पत्तनंतिट्ट मंडल अधिकारिणः नेतृत्वे संघः प्रवृत्तयः एकीकरिष्यति। केरळराज्ये पोन्नानी नवनिर्माण केन्द्रम् आगामिनि मासात् प्रभृति कर्मसज्जं भविष्यति। पोन्नानी नवनिर्माण केन्द्रात् निर्मितं प्रथम महानौः आगामिनि वर्षे डिसेम्बर् मासात् बहिर्गमिष्यति। पोन्नानी नवनिस्थान केन्द्रे 39 एकर् भूमिः हैदराबाद आस्थान नवनिर्माण संघः एव नवनिर्माणार्थं केरळ सर्वकारेण सह हस्ताक्षरं कृतवान् अस्ति। वर्तमानकाले 200 कोटि रूप्यकाणि व्ययीकृत्य निर्मातुं 2 आधुनिक नूतन नौकायोः आदेशः लब्धः इति संघः न्यवेदयत्। अस्य आदेशश्च सिङ्गपूर् राष्ट्रादेव समागतः अस्ति। प्रतिहोरं 200-400 किलोवाट् शेषियुक्त बैटरी द्वारा एव प्रवर्तमाने नौके एव निर्मितः स्तः। समुद्रतीरे मत्स्यबन्धन पद्धत्यर्थं सहायकराणि यानानि अपि निर्मातुं पद्धतिरप्यस्तीति हैदराबाद संघः निवेदयति स्म। धन्यवादः।